राजाधिराजाय प्रसज्ञतायिने नमो भयं श्रवणाय कुर्महे समेकामान् कामकामाय मह्यम् कामेश्वरो श्रवणो दधातु कुबेराय श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तद्गुरो नमः। अनुलशरतिभूतेषु गुहायाम् विश्वमूर्तिषु मय्यज्ञस्त्वम् वषट्कारस्त्वम् इन्द्रस्त्वम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मत्वम् प्रजापतिः सुन्दराभागो ज्योतिरथोऽमृतम् ब्रह्मभो सुभरोम् यो देवानाम् प्रथमम् पुरस्तात् विश्वादिरुद्रो महर्षिः हिरण्यगर्भम् वश्यतजायमानगुम् तनो देवस्वया स्मृत्यासयुनक्तो यस्माः परन्नापरमस्ति किञ्चिद्यस्मान्नानीयो नज्जायो स्वस्ति कश्चित् वृक्षजिवस्तब्धो दिवितिष्ठत्ये कस्ते नेदम् पुरुषेण सर्वम् न कर्मणा प्रजयाधनेन त्यागे नीके अमृतत्वमानजो परेण नागन्नीलम् गुहायाम् विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोग यतयः शुद्धसत्त्वाः हे ब्रह्मलोके दुपरान्तकाले परामृता परिमुच्यन्ति सर्वे चक्रम् विवापम् परमे स्वबोधम् यत्कुण्डलीकम् पुरमध्यसग्रस्तम् तत्रापि चक्रम् गगनम् वियोगस्तदन्तस्तदुपासितव्यम् यो वेदाधौ स्वरप्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्वमहेश्वरः कालैः हरित्वमापन्नैः इन्द्रायादि सहस्रयुगे अग्निर्बिभ्राट्टिवदनः वायुश्वेतसिकद्रुवः संवत्सरो विलोवर्णैः सुब्रह्मण्योगो सुब्रह्मण्योगम् सुब्रह्मण्यो स्वाधि सुब्रह्मण्ये तस्यास्ते पृथिवीपादः स्वाधि सुब्रह्मण्ये तस्यास्तेऽन्तरिक्षम् पादः स्वाधि सुब्रह्मण्ये तस्यास्ते द्यौः पादः स्वाधि सुब्रह्मण्ये तस्यास्ते दिशः पादः परो रजास्ते पञ्चमः पादः सानैषमूर्जम् धुक्ष्वा तेज इन्द्रियम् ब्रह्मवत्समन्नाद्यम् विलिभेत्पावयस्वतीम् देवानाम् धेनुगुम् सुदुघामनवस्फुरन्ति इन्द्रः सोमम् पिबतु क्षेमो अस्तु नः।